सुप्रभातं, नमस्कारः, स्वागतम् अत्र भवतां सर्वेषां दशमकक्षायाः संस्कृतशेमुषी पुस्तकपाठने। तृतीयः पाठः। पाठस्य नाम अस्ति व्यायामः सर्वदा पथ्यः। व्यायामः सर्वदा पथ्यः इत्युक्ते अत्र पाठस्य शीर्षके त्रीणि पदानि सन्ति। प्रथमं व्यायामः, द्वितीयं सर्वदा, तृतीयं पथ्यः। व्यायामः इत्युक्ते भवन्तः जानन्ति हस्तपादचालनं, पुनः योग इति अष्टाङ्गयोगस्य एकः भागः अस्ति व्यायामः। पुनः सर्वदा इत्युक्ते यदा कदापि, सदा अथवा यदा कदापि वयम् इच्छामः तदा, तो सदा इति सर्वदा। पथ्यः अर्थात हितकरः। अर्थः कः? तो अर्थः अयमस्ति यत् व्यायामः सदा सर्वदा एव हितकारकः भवति। भूमिका। एषः पाठः सुश्रुतसंहिता, आयुर्वेदस्य प्रसिद्धः ग्रन्थः अस्ति। चरकसंहिता, सुश्रुतसंहिता, एतौ द्वौ ग्रन्थौ आयुर्वेदस्य कृते प्रसिद्धतमौ ग्रन्थौ। एषः पाठः सुश्रुतसंहिता इत्यस्य एकः भागः अस्ति। अस्याः सुश्रुतसंहिता इति नामकस्य ग्रन्थस्य रचनाकारः भारतस्य प्राचीनतमः प्रसिद्धः वैद्यः आचार्य सुश्रुत द्वारा सुश्रुतसंहिता ग्रन्थः रचितः। तो अस्मिन् ग्रन्थे बहूनि स्थानानि सन्ति। अत्र स्थानानि इत्युक्ते भागः। तो अत्र बहूनि भागानि सन्ति, बहूनि स्थानानि सन्ति। तेषु स्थानेषु चिकित्सास्थानम् इति किञ्चन स्थानम् अस्ति। तस्मिन् आगतात् 24 अध्यायात् एषः पाठः स्वीकृतः अस्ति। अस्मिन् अध्याये आचार्यः सुश्रुतः व्यायामस्य परिभाषा, व्यायामेन जायमानान् लाभान् च बोधयति। शरीरस्य सौन्दर्यं, कान्तिः, स्फूर्तिः च, सहिष्णुता, आरोग्यं च इत्यादयः व्यायामस्य अंशाः सन्ति। अर्थात अस्माकं कृते यत् किमपि आवश्यकं, यत् अस्मभ्यं रोचते, शरीरस्य सौन्दर्यं, शरीरस्य कान्तिः, शरीरे स्फूर्तिः, अस्माकं क्रोधः बहु भवति अस्मासु, तु क्रोधस्य निराकरणं, तथा च आरोग्यं इत्युक्ते रोगहीनता, एतत् सर्वम् अपि व्यायामेन मिलति। तो अस्मिन् पाठे व्यायामस्य सम्पूर्णलाभाः, पुनः व्यायामस्य परिभाषा का अस्ति आचार्यः सुश्रुत
तो अत्र अस्मिन् पाठे व्यायामस्य परिभाषा उक्ता अस्ति, पुनश्च व्यायामस्य लाभाः अपि उक्ताः सन्ति। यदि हम हिंदी में बात करें तो यह जो पाठ है व्यायामः सर्वदा हितकारकः अथवा व्यायामः सर्वदा पथ्यः, व्यायाम सर्वदा हितकारी होता है और इसलिए हमें हमेशा व्यायाम करना चाहिए। यह जो पाठ है आचार्य सुश्रुत के द्वारा लिखा हुआ जो ग्रंथ है सुश्रुत संहिता। यहाँ पर एक बात ध्यान में रखना चाहिए कि जैसे आप लोगों ने रामायण अगर कभी पढ़ी हो तो रामायण में कांड होते हैं, वैसे ही सुश्रुत संहिता में और चरक संहिता में स्थान बताए गए हैं और उन स्थानों में सूत्र स्थान, चिकित्सा स्थान, औषधि स्थान इत्यादि करके अनेक प्रकार के स्थान बताए गए हैं और उनमें से कोई चिकित्सा नाम का स्थान है, उसके 24वें अध्याय से यह पाठ लिया गया है और इसमें इस पाठ में आचार्य सुश्रुत ने व्यायाम की परिभाषा और व्यायाम से होने वाले लाभों को बताया है, जैसे शरीर की सुंदरता, शरीर में चमक, शरीर में ऊर्जा और सहिष्णुता तथा स्वास्थ्य को लेकर के इस प्रकार के कई अंश इस पाठ में आपको आगे पढ़ने को मिलेंगे। तो अब हम पहले पाठ को शुरू करते हैं। प्रथमः श्लोकः शरीरायास जननम कर्म व्यायाम संजितम तत्कृत्वा तु सुखम देहम विमृत्नीयात् समन्ततः। एक बात फिर से दोहराएंगे। शरीरायास जननम कर्म व्यायाम संजितम तत्कृत्वा तु सुखम देहम विमृत्नीयात् समन्ततः। शरीरायास जननम कर्म व्यायाम संजितम तत्कृत्वा तु सुखम देहम विमृत्नीयात् समन्ततः। इदानीं पदच्छेदः अर्थात पदानां शब्दानां विच्छेदः कथम। शरीर आयास जननम, शरीरायास जननम, शरीर धन आयास अत्र दीर्घ संधि। तो शरीर आयास जननम कर्म व्यायाम संजितम तत् कृत्वा तु सुखम देहम विमृत्नीयात् समन्ततः। इदानीं पदपरिचयं पश्यामः। पदपरिचय अर्थात शब्दानां परिचयः। शरीरायास जननम अत्र अकारान्त नपुंसकलिङ्गवाक्यम्। अर्थः कः? शरीरस्य परिश्रमं यः उत्पादयति, तो शरीरस्य परिश्रमं यत् उत्पादयति तत् शरीरायास जननम। अर्थात शरीरस्य आयासः, शरीरस्य अत्र षष्ठी विभक्ति अस्ति, अस्ययोः आनाम् इति षष्ठी। पुनः शरीर आयास, शरीरस्य आयासः शरीरायासः अर्थात षष्ठी तत्पुरुष समासः। तो शरीरायासस्य जननम इत्युक्ते उत्पत्तिकर्ता शरीरे यः परिश्रमम् उत्पादयति तत् व्यायामः। पुनः कर्म इत्युक्ते क्रिया, व्यायाम संजितम, व्यायामः
संजितम इत्युक्ते नामकरणम। संजितम अर्थात नामकम अथवा नामकरणम। अर्थः कः तो शरीरस्य आयास जननम यत् कर्म अस्ति तस्य नाम व्यायाम इति। अर्थ क्या हुआ? शरीर में जो भी परिश्रम को उत्पन्न करता है, मतलब शरीर को जो मेहनती बनाता है, मेहनत करने के योग्य बनाता है, उस क्रिया या उस कार्य का नाम है व्यायाम। पुनः तत्कृत्वा, तत् अर्थात नपुंसकलिंग शब्द अस्ति तत्तेतानि नपुंसकलिंग पुनः सर्वनाम पदम। कृत्वा भवन्तः जानन्ति एव क्रिय धातु त्वा प्रत्यय अर्थात करके। तत्कृत्वा वह काम करके, तो सुखम देहम, देहम अर्थात शरीरम, सुखम इत्युक्ते आनंदम अथवा आनंदः, विमृत्नीयात्, वि उपसर्ग अस्ति, मृद अर्थात मर्दनम, नियात विमृत्नीयात् अर्थात मर्दनम कुर्यात्, समन्ततः संपूर्ण रूपेण अर्थात यदि व्यायाम किम तो व्यायामः तदस्ति यत् शरीरे ऊर्जायाः अथवा शरीरे परिश्रमस्य जननं करोति। यत् कर्म शरीरे परिश्रमं जनयति पुनः सुखस्य संचरणं करोति, पुनः दुःखस्य संपूर्ण रूपेण नाशः करोति, तत्कर्म अथवा तस्य नाम व्यायामः इति अस्ति। शरीर में जो परिश्रम को पैदा करता है और साथ में जो शरीर के अंदर शरीर में सुख का संचार करता है और दुखों को दूर करता है, उस क्रिया का नाम है व्यायाम। अर्थ क्या हुआ कि व्यायाम करने से शरीर में मेहनत करने की ताकत पैदा होती है, मन हमेशा प्रसन्न रहता है और दुख हमेशा दूर रहते हैं। तो इसलिए हमें व्यायाम करना ही चाहिए। पुनः अत्र संस्कृत भावार्थः यदा शरीरेण परिश्रमयुक्तं कर्म क्रियते स एव व्यायामः इति उच्यते। व्यायामस्य अनन्तरं जनः सुखपूर्वकं सम्पूर्णस्य शरीरस्य मर्दनं कुर्यात् इति भावार्थः। किञ्चित् प्रश्नोत्तरं पश्यामः। शरीरस्य परिश्रमेण उत्पन्नं यत् कर्म तत् किं कथ्यते? शरीरस्य परिश्रमेण उत्पन्नं यत् कर्म तत् व्यायामः इति कथ्यते। व्यायामः इत्युक्ते किं? व्यायामः इत्युक्ते शरीरस्य परिश्रमेण उत्पन्नं कर्म इति। व्यायामं कृत्वा किं भवति? व्यायामं कृत्वा सुखं भवति। केन सुखं भवति? व्यायामेन सुखं भवति। सुखी भवितुं किं करणीयं? यदि कोऽपि सुखी भवितुम् इच्छति तर्हि किं करणीयं? तो सुखी भवितुं व्यायामः करणीयः। द्वितीय श्लोकस्य केवलं वाचनं कुर्मः, अनन्तरम् अस्य भावार्थः पुनः अस्य पदपरिचयः अनन्तरं पश्यामः। शरीरोपचयः क्रान्तिर्गात्राणां सुविभक्तता
दीप्ताग्नित्वमनालस्यं स्थिरत्वं लाघवं मृजा। एक बार पुनः। शरीरोपचयः कान्तिर्गात्राणां सुविभक्तिता दीप्ताग्नित्वमनालस्यं स्थिरत्वं लाघवं मृजा। शरीरोपचयः कान्तिर्गात्राणां सुविभक्तता दीप्ताग्नित्वमनालस्यं स्थिरत्वं लाघवं मृजा। शरीरोपचयः अत्र शरीरस्य उपचयः इत्युक्ते शरीरोपचयः। पुनः अस्य विवरणम् अग्रिमां कक्षायां वयं पठामः। तावत् धन्यवादः।